శ్రీ గురుభ్యో నమః. హరి ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాం ముఖమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పతాన శృణ్వన్నోతిభిः సేదసాదనం. ప్రణో దేవీ సరస్వతి వాచేభిర్వాజినీవతి. ధీనామభిత్రయవతో గణేశాయ నమః. సరస్వత్యై నమః. శ్రీగురుభ్యో నమః. హరి ఓం. ఓం భ్రాతరగ్నిం భ్రాతరింద్రగం హవామహే. భ్రాతర్మిత్రావరుణః భ్రాతరశ్మినః. భ్రాతర్జితం భూషణం బ్రహ్మణస్పతిం. భ్రాతర్జితభగముగ్రగం హువేమ. భ్రాతర్జితభగముగ్రగం హువేమ. వయం పుత్రమతిథేర్హ్యో విదర్థాత్. ఆర్ద్రశ్చిద్ధిం మన్యమానస్థురశ్చిత్. రాజా సిద్ధిం భగం భక్షేభ్యః. భగప్రణేధర్భగः సత్యరాజः. భగేమాన్ ధియముత వదతన్నః. భగప్రణోధనయగో విరశ్వైః. భగప్రరవర్రవంతస్యామः. ఉతేదానీం భగవంతస్యామः. ఉత ప్రవిద్ధోతమధ్యేహన్నः. ఉతోదితా భగవన్ సూర్యశ్చ. అయం దేవానాగుం సుమతౌష్యామः. భగ ఏవ భగవాగుమస్తు దేవాః. తేన భయం భగవంతస్యామः. త్వం త్వావఘః సర్వహిజ్జో హవీమి. క్షణో భగపుర ఏతావవేహ. సమద్భరాయోషసో నమంత. తదిఘ్రావే వషుచయే పదాయ. అర్వాచేర్ణం వసుభితం వహన్నః. రసమివాశ్వావాజినః వహంతు. అశ్వావధేర్గౌమధేర్నౌషాశः. వీరమధేర్సతముచ్చन्तు భద్రాः. ధృతం దుహానాగుం విశ్వథ ప్రవీణాः. యూహ్యం పాదస్వస్తిభిः సదానः. यो मा आग्नेर्भागिरगुं सन्तमता भागुं सुगीर्षति. अभागमग्नेतं कुरु मामग्नेर्भागिनं कुरु. योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति. चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति. एवं वेद योपामायतनं वेद आयतनवान् भवति. अग्निर्वापामायतनम् आयतनवान् भवति. योऽग्निरायतनं वेद आयतनवान् भवति. आपो वाग्निरायतनम् आयतनवान् भवति. एवं वेद योपामायतनं वेद आयतनवान् भवति. वायुर्वापामायतनम् आयतनवान् भवति. यो वायोरायतनं वेद आयतनवान् भवति. आपो वै वायोरायतनम् आयतनवान् भवति. एवं वेद योपामायतनं वेद आयतनवान् भवति. असौ वै तपन्नवामायतनम् आयतनवान् भवति. यो मुष्यतपतः आयतनं वेद आयतनवान् भवति. आपो वा मुष्यतपतः आयतनम् आयतनवान् भवति. एवं वेद योपामायतनं वेद आयतनवान् भवति.
चन्द्रमा वापामायतनम् आयतनवान् भवति यश्चन्द्रमसायतनं वेद आयतनवान् भवति आपो वै चन्द्रमसायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वापामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद अप्सुराभं प्रतिष्ठितां वेद प्रत्येव तिष्ठति राजाधिराजाय प्रसीयसाहिने नमो वयं वै श्रवणाय कुर्महे सभे कामान् कामकामाय वश्यम् कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः हरेण राघं निहितं गुहायां विभ्राजते विशन्ति वेदान्तविज्ञानसुनिश्चितार्थात् संन्यासयोगात् यतयः शुद्धसत्त्वाः हे ब्रह्मलोके सुपरान्तकाले परामृतात् परिमुच्यन्ते सर्वे दह्रं विभावं परमेश्वबोधं यत्पुण्डरीकम्बुरमध्यसग्रस्थं तत्रापि दघ्रं गगनं विशोकस्तस्मिन् यदन्तः तदुपासितव्यम् यो वेदाधौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम् शरणं परमपावनं सत्यसायिनं गजाननं गणेशशरणं परमपावनं सत्यसायिनं गजाननं गणेशशरणं परमपावनं सत्यसायिनं गजाननं
भोलानाथ हरे जगदीशा
शिरडी साई द्वारक माई प्रशांति वासी साई राम शिरडी साई द्वारक माई प्रशांति वासी साई राम साई
शंभो मुरारे शंकर मुरारे शंभो मुरारे शंकर मुरारे हर पाणीधर शंकर मुरारे शंभो मुरारे शंकर मुरहर पाणीधर शंकर मुरारे समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु शान्ति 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 जय बोलो भगवान श्री सत्य साई बाबा जी की